नमस्कार मित्राणि शुभसन्ध्या। तो अद्य वयं SST अर्थात् SC एण्ड् SC डेवलपमेण्ट् विद्यालयेषु शिक्षकाणां नियुक्तिनिमित्तं 2022 या परीक्षा आसीत् तस्याः परीक्षायाः प्रश्नपत्रस्य साम्प्रतं वयं चर्चां कुर्मः एव। तो अचिरात् एव आरम्भं कुर्मः। प्रायः केवलं 30 प्रश्नाः सन्ति एव। सर्वेपि अत्र अद्य भागग्रहणं कुर्वन्तु। लिङ्क् अपि स्वमित्रैः साकमपि शेर् कुर्वन्तु, येन बहवः उपकृताः भविष्यन्ति। अतः पूर्वं ये केऽपि नूतनाः सन्ति सब्स्क्रैब् इत्यादिकं तु कर्तुम् अर्हन्ति। एतद् प्रश्नपत्रं भवन्तः प्राप्तुम् अचिरात् एव टेलिग्राम् मध्ये प्रविशन्तु। शीघ्रमेव अत्रापि वयम् अस्माकं टेलिग्राम् मध्ये प्रश्नपत्रम् अपि प्रेषयामः। तर्हि आरम्भं कुर्मः। प्रारम्भिकसमये संस्कृतसाहित्यसन्दर्भात् प्रश्नः भवति एव। गीतगोविन्दकाव्ये कति सर्गाः विद्यन्ते? प्रथमप्रश्नः एव भवति, गीतगोविन्दकाव्ये कति सर्गाः विद्यन्ते? 12 सर्गाः, 15 सर्गाः, 16 सर्गाः अथवा 10 सर्गाः? किञ्चित् भवन्तः यदा उत्तराणि वदन्ति तस्मिन् समये तद् आप्शन् किञ्चित् एकवारं स्पष्टरूपेण पश्यतु। यथा अत्र बि इति अस्ति प्रारम्भिकसमये, अनन्तरं सी इति अस्ति, डी इति अस्ति, ए इति अस्ति। अतः सम्यक् विकल्पमेव दृष्ट्वा वदन्तु, अन्यथा उत्तरं साक्षात् वदन्तु। वदमत्र सम्यक् उत्तरं किम् अस्ति? गीतगोविन्दकाव्ये कति सर्गाः विद्यन्ते? यद् वयं जानीमः, गीतगोविन्दकाव्यस्य स्रष्टा भवति एव जयदेवः इति। तत्तु अस्माकं ज्ञानं वर्तते एव। अतः गीतगोविन्दकाव्ये यदि वयं पश्यामः, गीतगोविन्दकाव्ये अस्माकं सर्गसङ्ख्या भवति 12 सर्गाः सन्ति। के च ते 12 सर्गाः? तत् सामान्यरूपेण इदानीं जानीमः। प्रारम्भिकसमये प्रथमसर्गः भवति सामोदो दामोदरः इति। द्वितीयसर्गः अस्ति अक्लेशकेशवः इति। तृतीयसर्गः अस्ति मुग्धमधुसूदनः इति। चतुर्थः अस्ति स्निग्धमधुसूदनः। पञ्चमः अस्ति सकाङ्क्ष्य पुण्डरीकाक्षः। षष्ठः अस्ति कुण्ठवैकुण्ठ इति। सप्त नागरनारायण इति। अष्टम विलक्ष्यलक्ष्मीपति इति। नवम मन्दमुकुन्द इति। दशम चतुरचतुर्भुज सानन्द दामोदर सुप्रीतिपीताम्बर। एवं प्रकारेण अत्र 12 सर्गाः सन्ति। एतदपि अस्माकं सामान्यं ज्ञानं भवेत्। यद् वयं पठामः दशावतारस्तुतिः, तदपि गीतगोविन्दे एव विद्यते एव। गीतगोविन्दसन्दर्भात् एव अनुन्यं तु प्रायः एकम् अथवा प्रश्नद्वयं तु प्रत्येकपरीक्षासु आगच्छति एव। अतः गीतगोविन्दविषयं भवन्तः सम्यक् रूपेण एव पठन्तु। तत्रापि गीतगोविन्दस्य रचयिता कः इति कदाचित् प्रश्नः तत्तु जानीमः, जयदेवः इति। तस्य पत्नी का आसीत् इति, तस्य पत्नी आसीत् पद्मावती इति। एतत् सर्वं सामान्यरूपेण अस्माकं ज्ञानं भवेत् एव। तर्हि अग्रे गच्छामः। अग्रे गमनात् पूर्वं सामान्यरूपेण गीतगोविन्द इत्युक्ते जयदेवः कस्य उपासकः आसीत् इत्युक्ते कृष्ण उपासकः आसीत्। एतदपि सामान्यरूपेण स्मरणे स्थापनीयं। स्थानं कुत्र आसीत् इत्युक्ते केन्दुबिल्लु इति ग्रामः आसीत् एव। एवं रूपेण ततः तस्मात् सन्दर्भात् प्रायः प्रश्नाः अपि आगच्छन्ति एव। तर्हि अग्रे गच्छामः, परवर्तिप्रश्नं प्रति गच्छामः। परवर्तिप्रश्नः अस्ति, गद्यशिक्षणस्य अङ्गानि कति इति। प्रश्नः वर्तते, गद्यशिक्षणस्य कानि कानि वा कति अङ्गानि इति। 2, 3, 4, 5 गद्यशिक्षणस्य अङ्गानि कानि इति। तर्हि अत्र पश्यामः चेत् अत्र गद्यशिक्षणस्य 3 अङ्गानि सन्ति। के च ते इत्युक्ते, ते च वर्तन्ते, क्षणमेकं, 3 अङ्गानि सन्ति। के च ते इत्युक्ते वाचनं, द्वितीय अस्ति व्याख्या, अग्रे अस्ति विचारविश्लेषणम्। एतत् स्मरन्तु किञ्चित्, परीक्षायां तु प्रश्नः एतादृशः आगच्छति एव। गद्यशिक्षणस्य अङ्गानि कानि इत्युक्ते गद्यशिक्षणस्य 3 अङ्गानि सन्ति। तद् स्मरणे पुनश्च एकवारं वदामि, स्मरणे स्थापयन्तु। प्रारम्भिकसमये अस्ति वाचनं, द्वितीय व्याख्या, तृतीय भवति विचारविश्लेषणम्। वाचनम् इतोपि किं भवति न, त्रिविधं भवति। एकं किमस्ति, प्रारम्भिकसमये शिक्षकः यद् किं भवति न उच्चस्वरेण पठति, तद् भवति आदर्शवाचनम् इति। स्मरन्तु, प्रारम्भिकसमये शिक्षकः आदर्शवाचनं करोति। शिक्षकः स्वयं स्पष्टरूपेण आदर्शवाचनं करोति, तेन छात्राणां किं भवति, प्रत्येकशब्दस्य सम्यक् उच्चारणज्ञानं भवति। कदाचित् प्रश्नः अपि आगमिष्यति, आदर्शवाचनस्य लक्ष्यं किम्? आदर्शवाचनस्य लक्ष्यं भवति, शिक्षकः स्वयं विषयं स्पष्टरूपेण पठति, तेन छात्राणां किं भवति, शब्दस्पष्टः भवति, विषयस्य अपि स्पष्टता आगच्छति। अनन्तरं किं भवति, अनुवाचनम् अस्ति। स्मरणे स्थापयन्तु। द्वितीय अस्ति किं वाचनम् इत्युक्ते अनुवाचनम्। अनुवाचने किं भवति, विद्यार्थिनाम् उच्चस्वरेण अनुवाचने पठन्ति, येन तेषामपि किं भवति, उच्चारणज्ञानं प्राप्तं भवति। आदर्शवाचने शिक्षकः उच्चैः पठति, अनुवाचने छात्राः उच्चैः पठन्ति। यदा शिक्षकः उच्चैः पठति तस्मिन् समये प्रसङ्गः स्पष्टं भवति। अनन्तरम् अस्ति मौनवाचनम् इति। एतत् स्मरणे स्थापयन्तु, मौनवाचनम् इति। अन्तिमं किम् अस्ति, मौनवाचनम् इति। विद्यार्थिनः मौनवाचनं स्वयमेव कुर्वन्ति। शिक्षकस्य अधीने यदि काचित् वाचनं भवति तद् भवति, यत्र शिक्षकः एव प्रमुखं भवति,
शिक्षकस्य अधीने एव छात्राः कुर्वन्ति तद्भवति अनुवाचनम् इति। मौनवाचनं छात्राः स्वयं कुर्वन्ति। मौनवाचनस्य कदाचित् प्रश्नः आगच्छति लक्ष्यं किम् अस्ति इति। मौनवाचनेन विषयः किं भवति, स्मरणे तिष्ठति। विषयस्मरणे चिरकालं स्थातुं मौनवाचनं करणीयम्। अतः एतद् त्रयः बिन्दवः भवन्तः स्मरणे स्थापयन्तु। त्रीणि अहम् उक्तवान् आसन्, एकं वाचनं, द्वितीय व्याख्या, तृतीय विचारविश्लेषणं। व्याख्यां किं भवति, यदा कष्टं शब्दम् आगच्छति यथा कठिनशब्दानां व्याख्यामपि भवति, पुनश्च वाक्यानां विभाजनं कृत्वा व्याख्या भवति। एवं व्याख्या अपि किं भवति, द्विविधम् आगच्छति तत्र। व्याख्यानमिति षड्विधं तत्र भिन्नम् अस्ति, तत्र व्याख्या द्विप्रकारकं भवति। अनन्तरं किं भवति, विचारविश्लेषणेषु किं भवति, समग्रभावस्य प्रकाशनं भवति, अन्तर्नीतकथामपि सः अभिव्यक्तं करोति, पुनश्च मुख्यविचारधारामध्ये अपि तत्र योजयति एव। अतः गद्यशिक्षणस्य अङ्गानि कानि कानि इत्युक्ते त्रीणि अङ्गानि पुनरेकवारं स्मरणे स्थापयतु, वाचनं, व्याख्या, विचारविश्लेषणम् इति। परवर्ती प्रश्नं प्रति गच्छामः। क्षणमेकं। प्रश्नः अत्र आगच्छति, माध्यमिकस्तरे संस्कृतं प्रति रुचि उत्पादनार्थं निम्नलिखितेषु कस्य उपायस्य उपयोगिता वर्तते। माध्यमिकस्तरे यदि भवन्तः संस्कृतं प्रति छात्राणां रुचि उत्पादयितुम् इच्छन्ति, ते निम्नलिखितेषु भवन्तः किं कर्तुं शक्नुवन्ति। तर्हि वक्तुं शक्नुमः एव, अत्र किं सम्यक् उत्तरं भवेत् एव। माध्यमिकस्तरे यदा संस्कृतं प्रति छात्राणां रुचि उत्पादयितुं वयम् इच्छामः, तस्मिन् समये किं कर्तुं शक्नुमः, अभिनयः, हास्यकणिका, सस्वरश्लोकावृत्तिः अथवा समस्यापूर्तिः। वदामः अत्र सम्यक् उत्तरं किं भवति, माध्यमिकस्तरे संस्कृतं प्रति छात्राणां यदि रुचि उत्पादयितुं भवन्तः इच्छन्ति, तदर्थं भवन्तः किं कर्तुं शक्नुवन्ति। तो प्रश्नं पश्यन्तु, माध्यमिकस्तरे संस्कृतं प्रति रुचि उत्पादनार्थं निम्नलिखितेषु कस्य उपायस्य उपयोगिता वर्तते। अभिनय, हास्यकणिका, सस्वरश्लोकावृत्ति, समस्यापूर्ति। यदि पश्यामः चेत् प्रायः प्रश्ने ये विकल्पाः सन्ति ते सर्वे अपि विकल्पाः समानम् इति एव भवति प्रायः। किन्तु वास्तविकरूपेण यदि अत्र पश्यामः, एतेषु चतुर्षु विकल्पेषु समस्यापूर्ति इति प्रायः न भवति एव। समस्याः समाधानं तेषां माध्यमिकस्तरे छात्राणां संस्कृतशिक्षणे आग्रहः उत्पादयति इति तु न चिन्तनीयमेव। पुनश्च हास्यकणिका कदाचित् लघुबालानां कृते आवश्यकं भवति, अतः अयं विकल्पः अपि न भवति। अनन्तरम् अभिनयस्य आवश्यकता तु भवति, तथापि तदौ पक्षयः सस्वरश्लोकावृत्तिद्वारा वयं माध्यमिकस्तरे छात्राणां संस्कृतं प्रति रुचि उत्पादनार्थं प्रयत्नं कर्तुं शक्नुमः। सस्वरश्लोकावृत्तिस्थाने यदि न भवति, सस्वरश्लोकावृत्तिः इति न भवति, तस्मिन् स्थाने वयम् अभिनयेन साकं गन्तुं शक्नुमः एव। अत्र सस्वरश्लोकावृत्तिः अस्ति, सस्वर यदि श्लोकस्य वाचनं कुर्मः, तेन किं भवति, छात्राणां माध्यमिकस्तरीयछात्राणां संस्कृतं प्रति पठनाय रुचि उत्पादनं भवति एव। परवर्ती प्रश्नः अस्ति, संस्कृतवातावरणनिर्माणे किं प्रधानकारकं भवति। यदि वयं जानीमः तु संस्कृतस्य वातावरणं तु निर्माणं करणीयमेव, संस्कृतवातावरणस्य निर्माणार्थं किं कर्तुं शक्नुमः एव, अथवा संस्कृतस्य वातावरणं निर्माणं कर्तुं किं कुर्मः इति। उपयुक्तपाठ्यक्रमस्य निर्माणं कुर्मः, उपयुक्तान् शिक्षकान् योजयामः, प्रशिक्षितः कुशलिनः शिक्षकान् योजयामः, अथवा कक्षाप्रकोष्ठः अपि उत्तमः स्यात्, अथवा संस्कृतस्य व्यवहारः इति। यदि संस्कृतवातावरणस्य निर्माणं कर्तुम् इच्छन्ति, तदर्थं किं करणीयं, प्रधानं कारकम् अस्माकं किं भवेत् न संस्कृतस्य व्यवहारः। यदि अधिकाधिकं वयं संस्कृतस्य व्यवहारं कुर्मः, तर्हि वयं किं कर्तुं शक्नुमः, संस्कृतमय वातावरणं निर्मातुं शक्नुमः एव। अतः विषये स्पष्टं जातं, संस्कृतमय वातावरणं कथं वयं निर्माणं कर्तुं शक्नुमः, संस्कृतस्य व्यवहारं यदि वयम् अधिकाधिकरूपेण कुर्मः, तर्हि संस्कृतमय वातावरणम् अपि वयं निर्मातुं शक्नुमः एव। परवर्ती प्रश्नं प्रति गच्छामः। एतेषु किं भाषायाः कौशलं न भवति। भाषायाः कौशलं तु वयं जानीमः एव, भाषाकौशलं किं किम् इत्युक्ते श्रवणम्, अनन्तरम् अस्ति किं भाषणं, द्वितीयम् आगच्छति भाषणं, तृतीयं भवति पठनं, चतुर्थं भवति लेखनं। भाषणं प्रथमे, क्षम्यतां, श्रवणं प्रथमे, भाषणं द्वितीये, पठनं तृतीये, एवं चतुर्थे लेखनम्। एतेषु यदि कः अपि न आगच्छति तर्हि सः भवति चिन्तनम् इति। अतः अत्र सम्यक् विकल्पः किं भवति, चिन्तनम् इति। भाषाकौशलेषु न आगच्छति इत्युक्ते चिन्तनमेव न आगच्छति। श्रवणं, भाषणं, पठनं, लेखनं सर्वं संस्कृतभाषया भवति, किन्तु भाषणं किञ्चित् न्यूनं भवति। परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्ने अस्ति, एतेषु किं संस्कृतशिक्षणस्य प्रमुखम् उद्देश्यम् अस्ति। किञ्चित् प्रश्नं कन्फ्यूस् युक्तम् अस्ति एव। एतादृशप्रश्नाः यदा आगच्छन्ति, किञ्चित् छात्राः अपि स्वयं कन्फ्यूस् भवन्ति। किमत्र पृच्छति, संस्कृतशिक्षणस्य प्रमुखम् उद्देश्यम् अस्ति। चत्वारः तु विकल्पाः सन्ति, प्रायः सर्वे विकल्पाः समानाः इति चिन्तयन्ति सर्वे,
किन्तु अत्र वदति संस्कृतशिक्षणस्य प्रमुखम् उद्देश्यं किम् एतेषु अस्ति इति। संस्कृतसाहित्यज्ञानं, नागरीलिपिज्ञानं, व्याकरणस्य अभ्यासः इति, अथवा भाषाकौशलानाम् अभ्यासः इति। पश्यन्तु कस्यचित् अत्र द्वयो विकल्पौ तु सम्यक् इति सर्वे चिन्तयन्ति, यथा भाषाकौशलानाम् अभ्यासः अथवा संस्कृतसाहित्यज्ञानम् इत्यादि तु आवश्यकं भवति, किन्तु लिपिज्ञानं शिक्षणस्य प्रमुख उद्देश्यं न भवति, व्याकरणाभ्यासः अपि न भवति, साहित्यज्ञानम् अपि कदाचित् शिक्षणस्य उद्देश्यं प्रमुख उद्देश्यं न भवति। अस्माकं शिक्षणस्य किं किम् उद्देश्यं भवति इत्युक्ते भाषाशिक्षणस्य उद्देश्यं भवति श्रवणं, भाषणं, पठनं, लेखनं, चत्वारि कौशलानि सन्ति। चत्वारि कौशलानि अथवा एतानि चत्वारि एव अस्माकं भाषाशिक्षणस्य लक्ष्यं भवति। तत्र भाषाकौशलानाम् अभ्यासः तेन स्वयमेव किं साहित्यपठनाय रुचिः आगच्छति। अतः वक्तुम् अत्र शक्नुमः अत्र सम्यक् विकल्पः किं भवति, भाषाकौशलानाम् अभ्यासः। यदि एषः चतुर्थविकल्पः न भवति तर्हि वयं प्रथमविकल्पे सह गन्तुं शक्नुमः एव। यदि प्रथममपि न भवति तस्मिन् स्थाने यदि अन्यविकल्पः भवति चेत् तर्हि व्याकरणाभ्यासः इति वक्तुं शक्नुमः। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। क्षणमेकं। अधोलिखितेषु किं श्रवणकौशलस्य साधनं न भवति? एतेषु चतुर्षु श्रवणकौशलस्य साधनं न भवति इत्युक्ते शिक्षण उपकरणसन्दर्भे प्रश्नः वर्तते एव। दूरवाणी, श्रवणयन्त्रं, पुस्तकम् अथवा गीतविधि। वयं तु जानीमः अस्माकं किं तत् शिक्षणसहायक उपकरणानि त्रिविधानि भवन्ति। एकं भवति श्रव्योपकरणम्, अपरं भवति दृश्योपकरणं, श्रव्योपकरणं, पुनश्च श्रव्यदृश्योपकरणम् इति। श्रव्योपकरणेषु के आगच्छन्ति यत्र येन वयं किमपि श्रोतुं शक्नुमः, यथा रेडियो अस्ति, मैक्रोफोन् अस्ति, पुरातनदूरवाणी भवति, केवलं तत्र श्रवणं भवति न तु दर्शनं भवति। तथैव अत्र किं किं भवति, दूरवाणी, श्रवणयन्त्रं, गीतविधि, एतानि त्रीणि किं भवन्ति, श्रवण उपकरणानि भवन्ति। किन्तु यदि पुस्तकं यदि वयं पश्यामः एतत् किम् अस्ति, दृश्य उपकरणम् अस्ति। अतः अत्र सम्यक् उत्तरं किं भवति, डी विकल्पः, यत् खलु तृतीयस्थाने अस्ति पुस्तकम् इति। अधोलिखिते श्रवणकौशलस्य साधनं किं न भवति, तद्भवति पुस्तकम् इति। अग्रे गच्छामः। उपकरणानि त्रीणि इत्युक्ते सहायक उपकरणानि त्रिविधानि भवन्ति। एकं भवति दृश्य, श्रव्य, दृश्यश्रव्य इति। दृश्य, श्रव्य, दृश्यश्रव्य इति। अग्रे गच्छामः परवर्ती प्रश्नं प्रति। एतेषु कः प्राथमिकस्तरे पद्यशिक्षणस्य विधित्वेन न स्वीक्रियन्ते? पद्यशिक्षणस्य प्राथमिकस्तरे एकवारं स्मरन्तु किञ्चित् एतत्। प्राथमिकस्तरे पद्यशिक्षणस्य विधित्वेन न स्वीक्रियते। तर्हि पश्यामः चेत् गीतविधि, अभिनयविधि, भाषानुवादविधि, व्याख्यानविधि। यदि प्राथमिकस्तरे यदि वयं छात्रान् संस्कृतं पाठयामः तस्मिन् स्थाने किं किम् आवश्यकम् इत्युक्ते गीतविधिद्वारा तु पाठनीया एव, अभिनयद्वारा अपि पाठनीयमेव, भाषा अनुवाद ट्रान्स्लेशन् मेथड् द्वारा पाठनीयमेव, किन्तु व्याख्या लेक्चर्शिप् मेथड् तत्र न आवश्यकं भवति। अतः प्रथमविकल्पत्रयम् अशुद्धं भवति। गीत इत्युक्ते तत्र गीतस्य पारायणं कृत्वा अथवा गीतं पठित्वा एव पठितुं शक्नुमः एव, अभिनयं कृत्वा अपि वयं पद्यं पाठयितुं शक्नुमः एव, अनुवाद ट्रान्स्लेशन् कृत्वा पाठयितुं शक्यते, किन्तु व्याख्या साक्षात् गीतं वदामः तस्य अर्थम् एवमेवम् अस्ति इति वदामः चेत् कदाचित् छात्राणां पठने रुचिः न आगच्छति। अतः किं भवेत्, तत्र प्राथमिकस्तरे पद्यशिक्षणाय किं करणीयम् इत्युक्ते व्याख्याविधिः न करणीयमेव, गीतविधिः, अभिनयविधिः, भाषानुवादविधिः इत्यादयः विधयः एव तत्र करणीयमेव। अस्तु, परवर्ती प्रश्नः अस्ति, व्याकरण अनुवादविधेः कः प्रवर्तकः इति? मोहनदासः, रामकृष्णगोपालभण्डारकरः, पाणिनि इति अथवा मम्मट इति। अत्र वक्तुं शक्नुमः एव व्याकरण अनुवादविधेः प्रवर्तकः कः इति। मोहनदास जानीमः एव, अत्यन्तं सरलः प्रश्नः अस्ति एव, वयं सर्वेपि जानीमः एतस्य किं तद् व्याकरणानुवादविधेः यदि प्रवर्तकः भवति स भवति रामकृष्णगोपालभण्डारकरः इति। तस्य नाम्ना एव किं भवति, एषा पद्धतिः अपि चलति, तस्य नाम किं भवति, भण्डारकरपद्धतिः इति। एतदपि जानीमः भण्डारकरपद्धतिः इति, तत्र अनुवादपद्धतेः एव अपरनाम भवति भण्डारकरपद्धतिः इति। अस्तु, एतस्य रामकृष्णगोपालभण्डारकर महोदयस्य एकं पुस्तकमपि वर्तते, तस्य नाम भवति बुक् आफ् संस्कृत पार्ट् 1 पुनश्च पार्ट् 2। कदाचित् प्रश्नः अपि भवति एव। तस्य भण्डारकरपद्धतेः अन्य एकं नाम अस्ति व्याकरण अनुवादपद्धतिः इति।
भण्डारकरस्य मतानुसारं भण्डारकरपद्धतिः चतुर्षु भागेषु विभक्तं भवति। एकमस्ति व्याकरण आधारितपाठः, तदनु अभ्यासः, तृतीये संस्कृतात् मातृभाषां प्रति अनुवादः, पुनश्च मातृभाषात् संस्कृतं प्रति अनुवादः। एवं प्रकारेण ऐसा पद्धति किं भवति, चतुर्षु भागेषु विभक्तं भवति। व्याकरणाधारितपाठः, अभ्यासः, संस्कृतात् मातृभाषां प्रति, मातृभाषात् संस्कृतं प्रति। एवम् आधारेण किं भवति, एषा किं भवति, चतुर्षु भागेषु विभक्ता भवति। काव्यप्रकाशं इत्युक्ते काव्यप्रकाशस्य रचनाकारः मम्मट। एतस्य विषये तु अस्माकं सामान्यं ज्ञानं तु अस्ति एव। कदाचित् प्रश्नः आगमिष्यति एव, तदर्थं सामान्यरूपेण तु ज्ञानं भवेत् एव। यथा रामकृष्णगोपालभण्डारकरस्य विषये ज्ञातवान्, तथैव मम्मट भवति, मम्मटाचार्यः इति तस्य पूर्णनाम भवति। काव्यप्रकाशस्य रचनाकारः भवति। पाणिनेः विषये तु वयं सर्वेपि जानीमः, व्याकरणस्य जनकः इति उच्यते। पुनश्च स एव किं भवति, अस्माकं पाणिनि अष्टाध्यायी इति ग्रन्थस्य रचनाकारः, सूत्रकारनाम्नापि प्रसिद्धः वर्तते एव। परवर्ती प्रश्नः अस्ति, एतेषु कः शिक्षणस्य सर्वप्राचीनविधिः? एतेषु सर्वप्राचीनविधिः का वर्तते? सर्वप्राचीनविधिः पश्यतु, परीक्षणविधिः, आगमनविधिः, व्याख्याविधिः, प्रत्यक्षविधिः। पश्यामः चेत् तत्र समीचीनविकल्पः किं भवति, यदि सर्वप्राचीनविधिः का वर्तते सा विधिः भवति व्याख्याविधिः इति। यतोहि किं भवति, अस्माकं वयं सर्वे तु जानीमः, परीक्षणविधिः, आगमनविधेः तु व्यवहारः व्याकरणशिक्षादाने भवति। एतदपि नूतने एव नवीन आधुनिकशिक्षापद्धत्यामेव आगच्छति। किन्तु यदा वयं पश्यामः व्याख्याविधिः सर्वप्राचीना आसीत् एव। अस्माकं यदस्ति किं प्रत्यक्षविधिः तु प्रवर्तकः प्रोफेसर् वकील् महोदय भवति। ततः पूर्वं हर्वटीयपञ्चपद्धतिः आसीत्। अनन्तरमेव प्रोफेसर् किं वकील् महोदय एव प्रत्यक्षपद्धतेः जनकः भवति। 1957 तमे वर्षे एव तदागच्छति। अतः सर्वप्राचीनविधिः का अस्ति चेत् तद्भवति व्याख्याविधिः एव भवति। व्याख्याविधेः प्रयोगः सर्वत्र भवति स्म, इत्युक्ते गद्ये पद्ये व्याकरण सर्वत्र भवति स्म। अतः सर्वप्राचीनविधिः का इत्युक्ते व्याख्याविधिः भवति एव। अग्रे गच्छामः। भाषा अध्ययनार्थम् अन्तिमप्रयत्नः कस्मिन् रूपे भवति? यदि भाषा अध्ययनं वयं कुर्मः, भाषाशिक्षणं वयं कुर्मः, तदर्थम् अन्तिमप्रयत्नः किं भवति? भाषणरूपे आगच्छति, तद् लेखनरूपे आगच्छति, वाचनरूपे आगच्छति, अथवा श्रवणरूपे आगच्छति? पश्यामः चेत् अत्यन्तं सरलः एव प्रश्नः अस्ति। अत्र सम्यक् विकल्पः किं भवति, भाषाशिक्षणार्थं यदि अस्माकम् अन्तिमप्रयत्नः किमपि भवति अथवा अन्तिमरूपं भवति, तदुच्यते लेखनरूपम् इति। इत्युक्ते श्रवणं भवति अस्माकं प्रथमं, द्वितीयम् अस्ति क्षम्यतां, भाषणम् अस्ति द्वितीयं, तत् वाचनं नास्ति, तत् पठनम् इति भवति तृतीयम्, अन्तिमे किम् अस्ति, अस्माकं लेखनम् इति चतुर्थं भवति। परवर्ती प्रश्नं प्रति गच्छामः। माध्यमिकस्तरे पद्यस्य अन्वयः केन करणीयः? माध्यमिकस्तरे पद्यस्य यदि वयम् अन्वयं कुर्मः तर्हि कथं कुर्मः? दण्डान्वयः, खण्डान्वयः, व्याख्या अथवा योजना इति चत्वारः विकल्पाः सन्ति। अत्यन्तः सरलः प्रश्नः अस्ति एव। पश्यामः चेत् अत्यन्तः एव सरलः प्रश्नः भवति। माध्यमिकस्तरे पद्यस्य अन्वयः कथं करणीयं भवति? दण्डान्वयः, खण्डान्वयः, व्याख्या, योजना। पश्यन्तु, व्याख्या तु न करणीया एव विद्यालयस्तरे, योजना अपि न करणीया। अतः अत्र सम्यक् विकल्पः भवति। अत्र किं भवति, पद्धतिद्वयमेव आगच्छति, इत्युक्ते विधिद्वयमेव आगच्छति। एकः अस्ति दण्डान्वयः, अपरः एकः अस्ति खण्डान्वयः। खण्डान्वयपद्धतेः प्रयोगः अस्माभिः लघुबालानां कृते, शिशूनां कृते कर्तुं शक्नुमः एव। किन्तु माध्यमिकस्तरीयछात्राः सन्ति चेत् तेषां कृते दण्डान्वयपद्धतेः प्रयोगं कर्तुं शक्नुमः एव। परवर्ती प्रश्नं प्रति गच्छामः। काव्यसज्जनयोग्यतायाः विकासार्थं कस्य अत्यन्तम् उपयोगिता वर्तते? काव्यस्य सज्जनयोग्यता इत्यादीनां विकासनिमित्तं कस्य उपयोगिता अत्यन्तम् आवश्यकं भवति? गानं, भाषात्मकक्रीडा, समस्यापूर्तिः अथवा अन्ताक्षरी? पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति, अन्ताक्षरी इति भवति अन्तिमविकल्पः एव। काव्यसज्जनयोग्यता इत्यादीनां विकासनिमित्तम् अत्यन्त उपयोगी यदि किमपि अस्ति चेत् तद्भवति अन्ताक्षरी इति। अन्ताक्षरी कुर्मः चेत् तेन किं भवति, काव्यस्य रचनाविषये ज्ञानं सामान्यरूपेण आगच्छति। नूतन सज्जन इति अस्ति इत्युक्ते सज्जन इत्युक्ते नूतनरूपेण निर्माणम् इति। एतेषु विषयेषु सामान्यरूपेण अस्माकं ज्ञानम् आगच्छति एव। अतः अत्र सम्यक् विकल्पः अस्ति अन्ताक्षरी इति। परवर्ती प्रश्नं पश्यामः। सस्वरपठनस्य किं प्रयोजनमस्ति? सस्वरपठनेन अस्माकं कः लाभः अस्ति? भावग्रहणं, शुद्ध उच्चारणं, काठिन्यनिवारणम् अथवा प्रश्नानां समाधानं? सस्वर यदि वयं पठामः तेन अस्माकं किं भवति न, भावग्रहणं भवति। एतत् स्मरणे स्थापयन्तु। सस्वरपठनस्य किं लक्ष्यम् इत्युक्ते, सस्वरपठनस्य अस्माकं लक्ष्यं भवति भावग्रहणम् इति। सस्वरपठनद्वारा श्लोकस्य भावं वयं ग्रहीतुं शक्नुमः एव। परवर्ती प्रश्नं प्रति गच्छामः। संस्कृतसाहित्ये रूपकस्य कति भेदाः वर्तन्ते? संस्कृतसाहित्यरूपकाणां भेदः किम् इति पृच्छति। सरलः प्रश्नः अस्ति एव। 10 भेदाः सन्ति। यथा रूपकम् इत्युक्ते केचते 10 इत्युक्ते नाटकं, प्रकरणं, भाण, व्यायोगः, समवकारः, डिम्ब,
इह मृगः अङ्कः वीथि प्रहसनं च एवं प्रकारे रूपकस्य दशभेदाः सन्ति। पुनरेकवारं वदामि, नाटकं प्रकरणं भाणव्यायोगः समबकारः डिम इह मृगः अङ्कः वीथि प्रहसनं च एवं प्रकारेण तद् दशभागेषु विभक्ताः सन्ति। परवर्ती प्रश्न अस्ति अभिज्ञानशाकुन्तलस्य नान्दीश्लोके कस्य आह्वानं कृतं? नान्दीश्लोके इत्युक्ते मङ्गलाचरणे। मङ्गलाचरणे कस्य आह्वानं भवति? विष्णोः, ईशस्य, गणेशस्य, ब्रह्मणः। पश्यामः चेत् तत्र समीचीनविकल्पः किं भवति? अभिज्ञानशाकुन्तलम् इति नाटके यदि अभिज्ञानशाकुन्तलनाटकस्य रचनाकारः तु वयं जानीमः कालिदासः इति। अभिज्ञानशाकुन्तलं नाटकं भवति, 7 अङ्कात्मकं नाटकं भवति। तत्रापि एकं श्लोकं प्रसिद्धं भवति, काव्येषु नाटकं रम्यं, तत्र अभिज्ञानशाकुन्तलं, तत्रापि चतुर्थाङ्कः, तत्र श्लोको चतुष्टयम् इत्युक्ते नाटकानां मध्ये यदि वयं पश्यामः चेत् अभिज्ञानशाकुन्तलस्य महत् इत्युक्ते प्रसिद्धिः बहु वर्तते एव। अतः तद्विषये वयं चर्चाम् एव इदानीं न कुर्मः। अभिज्ञानशाकुन्तलविषये तु अहमेकं स्वतन्त्रं वीडियो निर्मितवान्। सम्पूर्ण अभिज्ञानशाकुन्तलस्य सारांशः एकस्मिन् वीडियो मध्ये अस्ति, गत्वा प्लेलिस्ट् मध्ये भवन्तः द्रष्टुम् अर्हन्ति एव। अत्र आगच्छामः मङ्गलाचरणविषये किं भवति? मङ्गलाचरणविषये वदति अत्र अभिज्ञानशाकुन्तलस्य मङ्गलाचरणं नान्दीश्लोके कस्य आह्वानं भवति इत्युक्ते अष्टमूर्तिशिवस्य एव, अत्र ईश्वरस्य एव अत्र आह्वानं भवति। अत्र सम्यक् विकल्पः भवति ईशस्य इति। अत्र सम्यक् विकल्पः किम् अस्ति? ईशस्य इति भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। मातृशब्दस्य द्वितीया बहुवचने किं रूपं भवति? मातृशब्दस्य द्वितीया बहुवचने किं रूपं भवति? यदि मूलरूपेण अत्र पश्यामः चेत् अत्र शुद्धम् उत्तरमेव नास्ति। मातृशब्दस्य द्वितीयबहुवचने किं रूपम् इत्युक्ते अत्र शुद्धम् उत्तरमेव नास्ति। अत्र पश्यामः चेत् अत्र शुद्ध उत्तरं किं भवति? द्वितीयविभक्त्यां ऋकारस्य द्वित्वं भवति। अत्र ऋकारद्वयं भवति, किन्तु अत्र एकः एव ऋकारः अस्ति। अस्तु, तथापि वयम् एतेन सह एव गन्तुं शक्नुमः एव। मातृशब्दस्य द्वितीयबहुवचने किं रूपं शुद्धम् इत्युक्ते मातृः ऋकारस्य द्वित्वं भूत्वा एव भवति, तदेव शुद्धम् उत्तरं भवति। अहम् अत्र समीपे एव लिखामि एतद्, भवन्तः एतदपि द्रष्टुम् अर्हन्ति, विसर्गः भवति एव। अतः सम्यक् उत्तरं ऋकारस्य द्वित्वम् इति भवति एव। तथैव मातरम् इति पश्यामः चेत् मातरमेव किं भवति? द्वितीय एकवचने भवति। तथैव मातरौ इति पश्यामः चेत् मातरौ कुत्र आगच्छति इत्युक्ते माता माता मातरौ मातरः इति आगच्छति। किं नाम अस्माकं द्विवचने आगच्छति, प्रथम द्वितीय विभक्त्यामेव। अत्र मातृः इति कुत्र इत्युक्ते द्वितीय बहुवचने किम् इत्युक्ते अत्र मातृः इति ऋकारस्य द्वित्वं भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्न अस्ति, पश्यन्तु। सर्वस्त्रीलिङ्गे षष्ठीबहुवचने किं रूपं भवति? सर्वशब्दः तु वयं जानीमः, सर्वनामशब्दः अस्ति, एतस्य रूपत्रयं भवति, पुल्लिङ्ग, स्त्रीलिङ्ग, नपुंसकलिङ्ग। अतः स्त्रीलिङ्गे षष्ठीबहुवचने किं रूपं? सर्वासां, सर्वाभ्यां, सर्वस्याः, सर्वयोः। पश्यामः चेत् तत्र सम्यक् उत्तरं किं भवति? भवन्तः अपि वक्तुम् अर्हन्ति एव। सर्वशब्दस्य षष्ठीबहुवचने किं रूपम् इति वदति एव। सर्वशब्दस्य किं नाम तद् षष्ठीबहुवचने एकमेकं विकल्पं दृष्ट्वा गच्छामः चेत् तदपि अन्यरूपाणामपि सामान्यरूपेण ज्ञानं भविष्यति एव। अतः पश्यामः अत्र तत्र षष्ठीबहुवचने किं रूपं शुद्धम् इत्युक्ते षष्ठीबहुवचने सर्वासाम् इति रूपमेव तत्र शुद्धं भवति। अन्ये यथा सर्वाभ्याम् इति कुत्र कुत्र आगच्छति? तृतीया, चतुर्थी, पञ्चमी, द्विवचने एतयोः आगमनं भवति। सर्वस्याः पञ्चमी, षष्ठी एकवचने। सर्वयोः यदि वयं पश्यामः चेत् एतत् सर्वं किञ्चित् सामान्यरूपेण ज्ञातव्यं भवति। षष्ठी, सप्तमी, द्विवचने एव भवति एव। अतः अत्र सम्यक् उत्तरं किम् अस्ति? सर्वासाम् इति अस्ति। परवर्ती प्रश्नं पश्यन्तु। महाराजशब्दस्य स्त्रीलिङ्गे किं रूपं भवति? यदि वयं पश्यामः चेत् महाराज इति एकः शब्दः अस्ति, महाराजशब्दस्य स्त्रीलिङ्गरूपं किं भवति? चत्वारः विकल्पाः सन्ति एव, यथा महाराजी, महीयसी। महीयसी तु कदापि न भविष्यति एव, एतदपि सामान्यरूपेण ज्ञातव्यं भवति एव। परवर्ती समये अस्ति महाराज्ञी। यतोहि महीयसी मध्ये शब्दस्य प्रयोग परिवर्तनमेव भवति। पुनश्च किम् अस्ति अग्रे? महाराणी। अत्र वक्तुं शक्नुमः, अत्र शुद्धम् उत्तरं किं भवति? सर्वे अपि चतुर्+सु अत्र निष्पन्नं पदं किं? चतुर्षु, चतुर्मु, चतुर्षुषु अथवा चतुर्षु। अत्र वक्तुं शक्नुमः चतुर्+सु इति अत्र किं भवति? चतुर्+सु इति चतुर्षु इति एव शुद्धम् उत्तरं भवति एव। परवर्ती प्रश्नः अस्ति, क्षणमेकम्, अत्र सम्पूर्णवृत्तमपि लिखितम् अस्ति, यत्र भवन्तः द्रष्टुम् अर्हन्ति एव। मदालसचम्पू इत्यस्य कः रचयिता? मदालसचम्पू इति वयं पश्यामः चेत् मदालसचम्पू इति काव्यस्य रचनाकारः भवति त्रिविक्रमभट्टः इति। त्रिविक्रमभट्टस्य इतोपि एकः कृतिः अस्ति, तद् भवति नलचम्पू इति। अत्र त्रिविक्रमभट्टविषये सामान्यरूपेण
एतद् केन रचितम् इत्युक्ते महाकवि त्रिविक्रमभट्टेनैव रचितम् अस्ति। एतस्य नायिका कः इति भवति इत्युक्ते काव्यस्य नायिका भवति कुबलयश्च नायिका मदलसा इति अत्र किमेतं नायकः कुबल नायिका मदलसा भवति एव। पुराणस् यदि वयं पश्यामः चेत् अष्टमतः एकविंशति पर्यन्तम् एतस्य विषये वर्णनं भवति एव। परवर्ति प्रश्नं प्रति गच्छामः। मृच्छकटिकं कीदृशं रूपकं? मृच्छकटे रूपकं तु विषये प्रश्नः आसीत् एव। रूपकं तु किं भवति? रूपकाणां दशविधं भवति। अत्र पृच्छति मृच्छकटिकं कीदृशं रूपकम् इति। एकं नाटकमस्ति, प्रकरणमस्ति अथवा वीथिः अस्ति, किम् अस्ति इति प्रश्नं करोति। चत्वारविकल्पाः तु न सन्ति अत्र, केवलं किम् उच्यते तद् विकल्पत्रयम् अस्ति। पश्यामः चेत् एतत् किं भवति? मृच्छकटिकं वास्तविकरूपेण एकं किम् अस्ति? अस्माकं प्रकरणं भवति। एतत् स्मरणे स्थापनीयं भवति। मृच्छकटिकं किम् अस्ति? एतद् एकं प्रकरणं भवति। सामान्यरूपेण अपि वयम् अस्माकमपि मृच्छकटिकविषये ज्ञातव्यं भवति। यतोहि अत्र किं भवति? अत्र प्रमुखरूपेण चौरः, गणिका, दरिद्रब्राह्मणः, दासी, पुनश्च यः किं करोति, अस्माकं सेविङ्ग् इत्यादिकं करोति, एतेषां सर्वेषां विषये अत्र वर्णनं भवति एव। तदानीन्तन एव समाजं दृष्ट्वा एव एतस्य रचनामेव भवति। कदाचित् प्रश्नः अपि आगमिष्यति, इत्युक्ते मूर्च्छकटिकस्य रचनाकारः कः इति। अतः एतत् स्मरणे स्थापयन्तु। मूर्च्छकटिकस्य रचनाकारः भवति शूद्रकः इति। अग्रे गच्छामः। परवर्ती ततः पूर्वम् एतस्य नायकनायिकाविषये अपि सामान्यरूपेण ज्ञातव्यं भवति। यथा मृच्छकटिकस्य नायकः कः भवति इति कदाचित् प्रश्नः अपि आगच्छति एव। एतस्य नायकः कः भवति इत्युक्ते एतस्य नायकः भवति चारुदत्त, विप्रवर, दरिद्रब्राह्मण चारुदत्त, पुनश्च एतस्य नायिका भवति वसन्तसेना इति। एतदपि सामान्यरूपेण स्मरणे स्थापनीयं। केचन अंशाः एव, यथा मृच्छकटिकम् एकं प्रकरणमस्ति, एतस्य नायकः कः इत्युक्ते दरिद्रचारुदत्त इत्युक्ते विप्र दरिद्रब्राह्मण चारुदत्त इति भवति। पुनश्च अत्र का इत्युक्ते अत्र नायिका का इत्युक्ते वसन्तसेना एतस्य नायिका इति भवति। एतत् सामान्यरूपेण किञ्चित् स्मरणे स्थापनीयमेव। परवर्ती प्रश्नं प्रति गच्छामः। निम्नलिखितेषु किं बाणेन विरचितं? हर्षचरितं, बृहत्कथा, दशकुमारचरितम् अथवा वासवदत्ता? पश्यामः चेत् अत्र बाणस्य तु काव्यत्रयं प्रसिद्धं भवति। क्षम्यतां, बाणेन रचितं, बाणस्य विरचितं काव्यम् इत्युक्ते किं भवति? बाण इत्युक्ते बाणभट्टस्य कृति भवति। एकं तु एतद् हर्षचरितम् इति अस्ति। अन्यम् एकं हर्षचरितं वास्तविकरूपेण एका आख्यायिका अस्ति। अनन्तरं किं भवति? बाणस्य इतोपि एका कृतिः भवति। सा कृतिः किम् इत्युक्ते तस्य प्रसिद्धा कथा भवति, यद् उच्यते कादम्बरी इति। अनन्तरं चण्डीशतकम् इति अपरा एका कृतिः अस्ति एव। परवर्ती समये बृहत्कथा इति आगच्छति। एतदपि सामान्यरूपेण ज्ञातव्यं। बृहत्कथा भवति गुढाढ्यस्य बृहत्कथा भवति एव। तथैव दशकुमारचरितं कृति भवति दण्डीनः एव कृति भवति दशकुमारचरितं। तस्यापि कृतित्रयं भवति। यथा दशकुमारचरितम्, अवन्तिसुन्दरी कथा, पुनश्च अन्य एका अस्ति काव्यादर्श इति। तथैव वासवदत्ता अपि एषापि एका कथा भवति एव, न तु गद्यकाव्यमस्ति, कथा अस्ति। कथा कस्य कृतिः अस्ति? एषा भवति संस्कृतं नाटकम्, आख्यायिका वर्तते। वासवदत्ता इति नाम्ना एका राजसुन्दरी अस्ति, राजकुमारी, तस्य चरित्रविषये अत्र वर्णनं भवति। एतस्य रचनाकारः भवति सुबन्धुः इति। एतत् सर्वं किञ्चित् स्मरणे स्थापयन्तु एव। परवर्ती प्रश्नः पश्यन्तु। प्रतिमानाटकस्य कः कर्ता इति। प्रतिमानाटकस्य कर्ता कः इत्युक्ते भासः भवति। भासस्य विषयं पूर्वं बहुवारम् उक्तवान्। भासस्य प्रतिमानाटकं भवति। प्रतिमानाटकं रामायणसम्बन्धितनाटकम् अस्ति। प्रतिमानाटके यथा रामायणसन्दर्भे अस्ति, तथैव अन्ये अपि एकं नाटकम् अस्ति, यथा अभिषेकनाटकम् इति। तदपि नाटकं किं भवति? भासस्य कृतिः वर्तते, पुनश्च सा अपि कृतिः किम् उच्यते, किं भवति? रामायणसन्दर्भे भवति एव। यथा अन्ये कवयः सन्ति, यथा भवभूते कृतित्रयं भवति, उत्तररामचरितं, महावीरचरितम्, एवं प्रकारेण तस्यापि किं भवति? कृतित्रयं भवति। मालतीमाधवम् इति तस्य अन्य एका कृतिः अस्ति। पुनरेकवारं स्मरणे स्थापयन्तु। उत्तररामचरितं, महावीरचरितं, मालतीमाधवम् इति तस्य कृतित्रयं वर्तते। तथैव यदि वयं तु किम् इत्युक्ते शूद्रकविषये वयं यदि चर्चां कुर्मः, यतो हि सर्वेषां तु किम् एव कृतीनां विषये सामान्यरूपेण ज्ञातव्यं भवति। शूद्रकम् अपि किं भवति? मृच्छकटिकम् इति नाटकस्य अपि सः किमपि भवति? रचनाकारः भवति एव। मृच्छकटिकविषये तु वयं तु ज्ञातवन्तः एव, पूर्वमपि अस्माकं चर्चा विहिता आसीत् एव। तथैव अस्ति किमस्ति? भट्टनारायण अपरा एका अस्ति। भट्टनारायणस्य विषये अपि ज्ञातव्यं भवति। भट्टनारायणः भवति वेणीसंहारः इति, या खलु किं भवति? अस्माकं महाभारतसन्दर्भे वर्तते। महाभारतं यस्य उपजीव्यं काव्यं भवति, तस्मात् एव गृहीतं भवति एव। परवर्ती प्रश्नः अस्ति व्याकरणसम्पर्कीयप्रश्नः। द्वौ इव इत्यस्य सन्धिरूपं किं? द्वौ इव शब्दस्य सन्धिरूपं किं भवति? द्वाविव, द्विव, द्वौविव इति।
पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति, द्वौ इव शब्दस्य अत्र सन्धिरूपं किं भवति, द्वाविव इति भवति। कदाचित् प्रश्नः आगमिष्यति एषा सन्धिः कस्याः सन्धेः अन्तर्भुक्तं भवति, स्वरसन्धेः अयादेः सन्धेः एव अन्तर्भुक्तं भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। अभिज्ञानशाकुन्तले नाटके विदूषकस्य नाम किम्? अभिज्ञानशाकुन्तलं तु वयं जानीमः, तस्य किं तत्र तत्र किं वर्तते, विदूषकस्य नाम किम् अस्ति इति पृच्छति एव। यदि पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति, अभिज्ञानशाकुन्तलस्य नाटकस्य विदूषकस्य नाम किं भवति इत्युक्ते माधव्यः इति तस्य किं भवति, अभिज्ञानशाकुन्तलस्य विदूषकस्य नाम भवति एव, माधव्य इति भवति। एतत् किञ्चित् स्मरणे स्थापनीयं भवति एव। तथैव यदि विदूषकस्य प्रवेशः कुत्र कुत्र अस्ति इत्युक्ते द्वितीय अङ्के पुनश्च षष्ठे अङ्के, एतयोः अङ्के एव तस्य प्रवेशः अस्ति, अन्यत्र तस्य प्रवेशः नास्ति एव। शारदकवौ यदि पश्यामः चेत् शारदवधं भवति, तत्र एकः शिष्यः भवति, यः कणोषे एकः शिष्यः भवति। वसन्तकः कः अस्ति, भवन्तः तदेतत् कमेण्ट् बाक्स् मध्ये वदन्तु एव। प्रथमश्लोके भर्तुः इति शब्देन कः सूचितः? एतद् किम् अस्माकं मेघदूतसन्दर्भात् एव गृहीतमस्ति प्रश्नः। यद् भर्तुः इति शब्दस्य कः अर्थः, कं सूचयति भर्तुः इति शब्दः? भर्तुः इति शब्दः अत्र कुबेरम् एव सूचयति। परवर्ती प्रश्नं प्रति गच्छामः। रामगिरि आश्रमे तु अत्र सप्तमी कथं भवति? रामगिरि आश्रमे अत्र सप्तमी इति कथं भवति? भावे सप्तमी, निमित्तार्थसप्तमी, अधिकरणे सप्तमी अथवा निर्धारणे सप्तमी? एतद् अपि किम् उच्यते अस्माकं मेघदूतस्य प्रथमश्लोकः अस्ति एव, रामगिर्या आश्रमेषु, तस्मात् एव एतद् किं भवति, प्रश्नं गृहीतं भवति एव। स्वाधिकारात् प्रमर्तः, अत्र अधिकारशब्दस्य को अर्थः इति, कर्तव्यात्, अतिभारः, प्रेमभारः अथवा मूढभावः। स्वाधिकारात् इत्युक्ते स्वाधिकारात् प्रमत्तः इति वाक्यम् आगच्छति प्रथमश्लोके, तत्र कर्तव्यात् इति एव आगच्छति एव, सम्यक् उत्तरं भवति। अन्तिमः प्रश्नः अस्ति, नदीसंज्ञा किं बुध्यते? नदीसंज्ञा किं बुध्यते एव? अत्र पश्यामः चेत् नदीसंज्ञा किं बुध्यते, यु स्त्रियाम् आख्यो इति। तत्र व्याकरणे किम् अस्ति, एतत् यु स्त्रियाम् आख्यो इति, स्त्रीवाचकशब्दानां क्षेत्रे नदी इति तत्र परिभाषाप्रकरणे वर्तते एव, यथा नदी, सखी इत्यादयः इति। अतः एतदेव आसीत् अद्यतन सत्रं, यत्र वयं SSD 2022 मध्ये ये प्रश्नाः आसन् तान् तु चर्चां कृतवन्तः। आगामिसत्रे पुनश्च मिलामः, इतोपि प्रश्नान् चर्चां कुर्मः। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं, शुभरात्रि, धन्यवादः।